नमो नमः। अहम् अस्मि योगेन्द्र भारद्वाजः। सम्प्रति अहम् जवाहरलाल नेहरू विश्वविद्यालयस्य संस्कृत प्राचीविद्या अध्ययन संस्थानतः सोदरतो अस्मि। अस्याम् वेव्स अन्ताराष्ट्रिय संगोष्ठ्यां भवताम् भवतीनां च हार्दिकं स्वागतं व्याहरामि। वेव्स अर्थात् वाइडर एसोसिएशन ऑफ वैदिक स्टडीज पक्षतः समेषां विद्वज्जनानां विदुषीनां च समासां विदुषीनां स्वागतं करोमि। वेव्स द्वारा आयोजित इयं चतुर्दश अंतरराष्ट्रीय संगोष्ठी राष्ट्रीय संगोष्ठी अस्ति। अस्याः संगोष्ठ्याः मुख्य विषयोस्ति वैदिक ज्ञानस्य वर्तमान विश्वस्य उपरि प्रभावः। अस्याम् श्रृंखलायाम् सम्प्रति एका संस्कृत संभाषण विशिष्ट चर्चा स्यात्, यस्य प्रमुख विषयोस्ति वसुधैव कुटुम्बकम् इत्यस्य अध्यन्तरजालं कोरोना कालेन वर्धता। अस्याम् संगोष्ठ्यां सप्त संस्कृतज्ञाः सन्ति, येषां परिचयम् अहं ददामि इति। अस्माकं मध्ये सप्त विचारकाः विदुषाः सन्ति। प्रथमस्तावत् डॉक्टर नारायणदत्त मिश्र महोदयः संपादकः प्रवाचकश्च दूरदर्शनं भारतम्। अग्रिम वक्ता डॉक्टर रत्नेश त्रिवेदी महोदयः उत्तर प्रदेश संस्कृत संस्थानतः लखनऊ उत्तर प्रदेशीयः। अग्रिम वक्त्री डॉक्टर मनोरमा जी महोदयः असिस्टेंट प्रोफेसर सहायकाचार्य उच्च शिक्षा विभाग उत्तर प्रदेश सर्वकारः भारतम्। अग्रिम वक्ता डॉक्टर ईश नारायण द्विवेदी महाभागः असिस्टेंट प्रोफेसर सहायकाचार्य उच्च शिक्षा विभाग उत्तर प्रदेश सर्वकारः। अग्रिम वक्त्री सुश्री शिप्रा महोदया पीएचडी शोध छात्रा विद्यावारिधि संस्कृत प्राच्य विद्या अध्ययन संस्थान जवाहरलाल नेहरू विश्वविद्यालय नवदेहली भारतम्। अग्रिम वक्त्री अस्ति सुश्री प्रज्ञा महोदया प्रवाचकः दूरदर्शनं वार्तावली शोध छात्रा अपि अस्ति दिल्ली विश्वविद्यालयतः शोध कार्यं करोति। अग्रिम वक्ता अपि अस्ति श्री धीरज मिश्र महोदयः सहायकाचार्यः असिस्टेंट प्रोफेसर केंद्रीय संस्कृत विश्वविद्यालयस्य मुंबई परिसरतः। अत्र भवताम् अस्यां संगोष्ठ्यां समेषां समासां विदुषां विदुषीनां च हार्दिकं स्वागतं पुनः पुनः व्याहरामि नमस्करोमि। सम्प्रति अहम् अस्य कार्यक्रमस्य संचालनार्थं गत्यर्थं वा डॉक्टर नारायणदत्त मिश्रं आमन्त्रितं करोमि आह्वयामि। डॉक्टर नारायणदत्त मिश्र महोदयः अस्तु। नमः सर्वेभ्यः। यथा भवन्तः ज्ञातवन्तः विषयः वर्तते कोरोना काले वसुधैव कुटुम्बकम् इत्यस्याः भावनायाः अध्यन्तर्जालम् अन्वर्थता। प्रश्नः उद्भवेत् नाम यत् कथं वसुधैव कुटुम्बकम् इत्यस्य वचनस्य संगतिः अत्र अस्माभिः कार्यते इति। वस्तुतः सार्वत्रिकम् इदं वचनं, सार्वकालिकम् इदं वचनं, परन्तु इदानीं कोरोना काले विशेषतः अन्यस्मिन् स्वरूपे अस्मत्समक्षम् इदं वचनम् उपस्थितम् अस्ति। अत एव प्रासङ्गिकतरम् इदं वचनम्, अत एव नाम इदं वचनम् आधृत्य एव चर्चा इदानीम् आयोज्यमाना अस्ति। यथा भवन्तः ज्ञातवन्तः यत् अत्र मां समेत्य तत्र षट् अन्येपि वक्तारः वक्त्र्यश्च सन्ति। तर्हि अत्र प्रारभे प्रथमप्रश्नद्वारा तत्र रत्नेश त्रिवेदीवर्यम् अहं प्रथमं प्रश्नं करोमि। ततः यत् प्रश्नः वर्तते यत् कोरोना एरा इति आङ्ग्ले वदामः, कोरोना कालः अस्ति वैश्विकपरिप्रेक्ष्ये, तथा विधा महामारी काचित् इदानीं यावत् न श्रुता आसीत्। यत् महामारी तु अयं शब्दः तु श्रुतः आसीत्, परन्तु वैश्विकी महामारी इति कश्चन नाम नवीनः शब्दः। तस्मात् कोरोना एरा इति नामान्तरणम् अस्माभिः सर्वदैव श्रूयते। तर्हि कोरोना काले यदि साक्षात् शब्दम् अनूद्य वदामि, वैश्विके परिप्रेक्ष्ये कोरोना काले विभिन्नसंस्कृतीनां सम्मेलनं जायमानमस्ति। तत्र अध्यन्तर्जालं तत्र किं वस्तु जातं जायमानमस्ति,
तस्य कथं प्रयोगः विभिन्नानां वस्तूनां विभिन्नानां सांस्कृतिकसम्मेलनानाम् उद्देश्यं कथं प्रपूरितं भवेत् एतस्मिन् विषये किं चिन्तयति तत् पुरस्करोतु स्वधिया रत्नेश त्रिवेदी महोदयैः सम्भवतः रत्नेश त्रिवेदी नोपलभ्यते अत्र अत्र नास्ति तर्हि मनोरमा महोदया तत्र उत्तरितुं शक्नोति वा एतस्य उत्तरं यतो हि द्वितीया वक्त्री इयमेव तत्र भवती तत्र भवत्याः स्वरः न श्रूयते आम् अस्तु धन्यवादः नमः सर्वेभ्यः प्रश्नोऽयं यत् कोरोना काले कथं वयं स्वकीयां संस्कृतिः प्रसारं प्रचारं कर्तुं शक्नुमः अथवा संस्कृतस्य वृद्धिः कथम् अभवत् कोरोना समये अयमेव प्रश्नः महोदय नारायणदत्तजी जी नारा विभिन्न संस्कृतीनां सम्मेलनं जायमानमस्ति तत्र अन्तर्जालीय माध्यमेन अन्तर्जालमाध्यमेन कथमिव विशेषप्रचारः भवेत् जायमानम् अस्ति जायमानः अस्ति प्रचारः परन्तु इतोपि कथं कार्यं विभिन्नं अस्ति एवमस्ति यद् अस्माकं सोशल् मीडिया अस्ति इदानीम् अस्माकं कोरोना समये यथा कोरोना प्रसङ्गः एव अस्ति अस्माकं देशः दशवर्षे अग्रे आगतः यथा वयं पूर्वं सोशल् मीडिया मध्ये यथा फेसबुक ट्विटर इंस्टाग्राम यूट्यूब इत्यादि ये केऽपि स्थानकं सन्ति तत्र वयं स्वल्पः एव स्वल्पगति अस्माकं देशस्य आसीत् किन्तु इदानीं कोरोना कारणेन दशवर्षे अग्रे आगता वयं यतोहि कनिष्ठः बालकः अपि कक्षा इत्यादिकं करोति तत्र सर्वेषाम् अकौंट अस्ति अतः यत्र वयं दशवर्षानन्तरम् अभविष्यं तत्र वयम् इदानीम् आगतः एकः तु बहु लाभः अस्माकं देशस्य एतद् अभवत् पुनः सर्वेषां सांस्कृतिकसम्मेलनं तत्र भवति तेन ज्ञायते यत् अस्माकं संस्कृतिः कियत् सुदृढा कियत् अस्माकं संस्कृतिः पुरातना अस्ति यतोहि तत्र न केवलं हिन्दी आङ्ग्लं तमिल तेलुगु वा अपि तु तत्र संस्कृतस्य अपि तत्र संवर्धनम् अस्ति अत्र सम्मेलनस्य कृते यदि अहम् उदाहरणदृष्ट्या पश्यामि वदामि च यदा लॉकडाउन अभवत् तदा वयं संस्कृतसम्भाषणं प्रारब्धवन्तः तत्र संस्कृतसम्भाषणे न केवलं भारतदेशे अपि तु विश्वे अपि विश्वस्य अपि जनाः अत्र आसन् तर्हि एकं सम्भाषणं वर्गं समाप्तं पुनः ते पृच्छन्ति अग्रे किं यतोहि ते संस्कृतज्ञः न ते विभिन्न विभिन्न सांस्कृतिक तेषां पृष्ठभूमि भिन्नः भिन्नः आसीत् किन्तु ते एतावत् रुचिपूर्णा संस्कृतं पठितवन्तः यतोहि अत्र सोशल् मीडिया माध्यमेन वयं परस्परं वार्तालापं कुर्मः PPT द्वारा पाठयामः च पुनः तेषां रुचि वर्धिता ते पृच्छन्ति अग्रे किं तर्हि अग्रे इण्टर्मीडियेट् वर्ग चालितम् अग्रे किं पुनः शास्त्रकक्षा अपि प्रारब्धा अग्रे किम् इदानीं केवलं सोशल् मीडिया द्वारा एव संस्कृतभारती पक्षतः बहवः सम्भाषण वर्गः प्रचलितः तदनन्तरं बहवः संस्कृतशिक्षकाः उत्पन्नाः इदानीं ते केवलं संस्कृतसम्भाषणं कृत्वा एव संस्कृतं पाठयन्ति अतः महान् उपलब्धिः अस्ति अतः तत्र सम्पूर्णसंस्कृतिः एकस्मिन् एव चैनल मध्ये एकस्मिन् एव स्थानके वयं द्रष्टुं शक्नुमः और अनेन एव प्रसारः भवति अस्तु धन्यवादः द्वितीयः प्रश्नः ईशनारायण महोदयेन पृच्छ्यते यः प्रश्नः वर्तते गभीरः नाम यतोहि अत्रैव सारः वर्तते प्रश्नस्य नाम विषयस्य शीर्षकस्य यत् वसुधैव कुटुम्बकम् इत्यस्याः भावनायाः कः अभिप्रायः तत्रापि अध्यन्तर्जालं नाम अन्तर्जालीये युगे तत्र वसुधैव कुटुम्बकं वस्तुतः तु सापेक्षः शब्दः वर्तते नाम सामाजिकस्तरे वसुधैव कुटुम्बकम् इत्यस्याः भावनायाः तत्र स्वरूपम् अस्मत् समक्षम् आयाति मानसिकेऽपि आयाति सांस्कृतिकेऽपि परिदृश्य आयाति परन्तु अत्र अध्यन्तर्जालम् अयं शब्दविशेषः उपात्तः वर्तते तर्हि भवदीयः नाम भवदीयं वैमत्यम् अस्ति वा सहमत्यम् अस्ति वा अत्र कः विचारः वर्तते भवान् वदतु इदानीम् उत्तरतु किमस्ति सर्वान् विदुषः प्रणम्य अहं स्वकीयं वाचां प्रारभे
नमः सर्वेभ्यः श्रीमद्भिः यादृशः प्रश्नः पृष्टः वस्तुतः भारतीयसंस्कृतेः एतदेव मूलं तत्त्वमस्ति यत् तत्त्वं विश्वस्मिन् चकास्ति कारणं भवन्तः पृच्छन्ति वसुधैव कुटुम्बकम् इत्यस्य का उपयोगिता तर्हि भारतीय संस्कृतस्य यत् ज्ञानम् अस्ति संस्कृतस्य संस्कृतेः तदेव अस्ति वसुधैव कुटुम्बकम् यतोहि अस्मदीया या संस्कृतिः तस्यां संस्कृतौ अस्माकं ये ऋषयः आसन् तैः उक्तं किम् अयं निजः परो वैति गणना लघु चेतसाम् उदार चरितानां तु वसुधैव कुटुम्बकम् इत्येवं भूता या भावना अस्ति एषा भावना दरीदृश्यते पदे पदे किन्तु कारणं साम्प्रतम् एषा समस्या समागता वयम् इदानीमपि पश्यामः वसुधैव कुटुम्बकम् इत्येवं भूतानि तत्त्वानि कुत्र सन्ति एवं भूतानां तत्त्वानां समाजाय राष्ट्राय विश्वाय का उपयोगिता अस्ति महान् महत् दौर्भाग्यम् अस्माकं यत् इदानीमपि एवं भूतानि यानि तत्त्वानि सन्ति तेषां तत्त्वानां विषये प्रश्नः क्रियते एतानि तत्त्वानि तु विश्वस्मिन् प्रसारितानि सन्ति सर्वत्र उच्यते सर्वत्र यानि कानि अपि दर्शनानि सन्ति तेषु तेषु दर्शनेषु एवं भूतायाः दुर्भावनायाः निवारणाय एव उक्तं किं यत् अस्माकं स्वत्वम् अस्ति स्वपर इत्यनयोः शब्दयोः नाशाय एव भारतीय दर्शनं प्रावर्तत तदेव उच्यते वसुधैव कुटुम्बकम् सर्वत्र भारतीय संस्कृतौ न केवलं पश्यन्तु ईशोपनिषदि उक्तं यस्तु सर्वाणि भूतानि आत्मन्नेवानुपश्यति तत्र सर्वभूतेषु चात्मानं ततो न विजुगुप्सते अर्थात् समेष्वपि प्राणिषु यः कश्चित् विवेकी बुद्धिमान् ज्ञानवान् यः भवति सः समेष्वपि प्राणिषु एकत्वभावनया भवति एकत्वभावनया अभिप्रेरिता या धी तया धिया यः पश्यति स एव पण्डितः भवति सर्वत्रैव समत्वभावः न कुत्रापि एवं भूतः भावः अस्ति यत्र वसुधैव कुटुम्बकम् इत्येवं भूता भावना न भाव्यते अस्माभिः अतः अग्रेपि कथयति उपनिषद्कारः यत्र यस्मिंस्तु सर्वाणि भूतानि आत्मैवाभूत् विजानतः तत्र को मोहः को शोकः एकत्वमनुपस्यतः इत्येवं भूता भावना अस्ति कारणम् अस्माभिः कदापि न एवं भूतः प्रश्नः कृतः यत् एषः ब्राह्मणः एषः कथं जातीयकः अन्यजातीयकः इत्येवं भूता भावना भारतीय उपनिषत्सु न विद्यते अतः एतावत् महद् गभीरं चिन्तनं यस्मिन् विश्वमेव आश्रितं वर्तते विश्वस्य समेपि देशाः एतस्मिन् मार्गे कार्यरताः सन्ति यत् कथं विश्वबन्धुत्वस्य या भावना अस्ति सा भावना समेषु अपि जनसामान्येषु हृत्सु प्रसरेत तादृशं यद्विदमस्ति तद्विदं भारतीयशास्त्रेषु एव विद्यते न अन्यत्र कुत्रापि अस्ति पश्यन्तु भवन्तः अध्यन्तर्जालं ग्लोबलैजेशन् इत्येवं भूतः यः शब्दः ग्लोबलैजेशन् अन्तर्जालम् इत्येवमादि शब्दानां कल्पना अस्माभिः पूर्वस्मात् कालात् एव आक्रियत् इदानीम् एवं भूता या महामारी एषा महामारी समग्रमपि विश्वम् इदानीं नाशयन्ती अस्ति न जाने विश्वस्य का स्थितिः कीदृशी स्थितिः भविष्यति इदानीमपि अनिश्चितता अस्ति तथोपि एवं भूते अपि विकराले कराले कलिकाले अस्माकं यद् दर्शनम् अस्ति तदस्मान् प्रेरयति पश्यन्तु कोरोना कालः आसीत् किन्तु यावन्तोऽपि जनाः यत्र कुत्रापि आसन् ते यत्किमपि कर्तुं ते समर्थाः आसन् ते स्वकीयेन प्रयासेन स्वकीयेन सामर्थ्येन यत्किमपि कर्तुं समर्थाः ते समग्रस्यापि जनसामान्यस्य ते सहायतां कृतवन्तः इत्येवं भूता या भावना अस्ति यत्पिण्डे तद्ब्रह्माण्डे इत्येवं भूता या भावना अस्ति यदल्पं तन्मर्त्यं यद्वैभूमा यत्सुखम् इत्येवं भूता या भावना अस्ति एषा भावना समग्रं विश्वम् एतदेव पाठं पाठयन्ती अस्ति यत् एतत् समग्रं विश्वं वसुधैव कुटुम्बकम् इत्येतस्यैव आधारभूतम् अस्ति पश्यन्तु भवन्तः अस्माकं ये ऋषयः आसन् त
तैः पूर्वस्मादेव उक्तं किं यत्र विश्वं भवत्येक नीडम् इत्येवं भूताया भावना अस्ति साम्प्रतम् अन्तर्जालस्य युगं प्रचलति अन्तर्जालिके युगेस्मिन् वयं सर्वे एकस्मिन् स्थाने उपवस्य आविश्वात् वयं संभाषणं स्वकीयं यत्किमपि अस्ति आदान प्रदानम् एकस्मिन् स्थाने उपविश्य कुर्मः अतः कोरोना कालेपि वसुधैव कुटुम्बकम् इत्येवं भूतस्य कार्यक्रमस्य इत्येवं भूतस्य चिन्तनस्य सततं या ज्ञानधारा प्रवहन्ती अस्ति सा ज्ञानधारा अन्तर्जाल माध्यमेन जायमाना अस्ति अपरमपि पश्यन्तु भारते पश्यन्ति वयं सर्वदैव भावयामः विभावयामः किं सङ्गच्छध्वं संबद्धध्वं संवोमनांसि जानतां पश्यन्तु वसुधैव कुटुम्बकम् इत्येवं भूताया भावना अस्ति तस्याः भावनायाः उद्भावकानि यानि तत्त्वानि सन्ति तानि तत्त्वानि किं कानि च तानि तत्त्वानि सङ्गच्छध्वम् अर्थात् न केवलं भारतीयाः सङ्गच्छध्वम् यूयं समग्रस्य विश्वस्य यावन्तोऽपि जनाः ते सर्वे सहैव चलेयुः संबद्धध्वं संभो मनांसि जानतां अर्थात् एवं भूताया भावना अस्ति एतस्याः भावनायाः प्रतिपादकं यद् राष्ट्रमस्ति तादृशं राष्ट्रं भारतमेव भवितुं शक्नोति विश्वे अन्तर्जालेपि सा भावना प्रस्तुतीकारयितुं भावकं राष्ट्रं भारतमेव अस्तु इदानीं संचालक महोदयेन इदानीं धन्यवादाः तत्र कथनस्य इदमेव तात्पर्यं यत् यथा भावना पूर्वतः प्रसृता अस्ति सा एव भावना अन्तर्जाले अन्तर्जालद्वारा अपि उद्भावयितुं शक्या इति बहु शोभनम् एवमेव प्रचलति अपि यथा विभिन्नाः सङ्गोष्ठ्यः आयोज्यन्ते विभिन्नानि सम्मेलनानि आयोज्यन्ते तत्र इयमेव भावना वसुधैव कुटुम्बकम् इत्यस्य एव साक्षात् गमनं न इदानीं भाव्यते तर्हि विचारमन्थनद्वारा सा एव भावना प्रस्फुटीकार्यते क्रियते अपि कार्यते अपि एवम् अस्माभिः दृश्यते तस्मात् अन्तर्जालयोगिनः यः वर्तते समयविशेषः तत्रापि सा भावना अत्र स्फुटीभवति स्फुटीजायमाना स्फुट्यते इति सा भावना अस्तु अपरः प्रश्नः अग्रिमः प्रश्नः वर्तते अग्रिमा वक्त्री वर्तते क्षिप्रा क्षिप्रामुद्दिश्य अयं प्रश्नः यत् आत्मनिर्भरं भारतम् इति इदानीम् अस्माभिः सर्वैः श्रूयते प्रधानमन्त्रिणः वक्तव्यमपि अथ पूर्वतः एव प्रसृतम् इदं वचनम् अपरेण केनचित् प्रसिद्धेन वक्त्रा इदं पुनः अपि सन्दिष्टम् अस्तु तर्हि आत्मनिर्भरता तु आवश्यकी एव तत्र विभिन्नाः कलाः अपि नाम प्रकाश्यमानाः सन्ति अस्मिन् कालविशेषे कालखण्डे यतः कश्चित् कार्यं तथा न करोति यथा चिरपरिचितं कर्म कश्चित् न कुर्वन् अस्ति तर्हि तत्र कर्मविशेषः एव सम्पादनीयः भवति विभिन्नाः कलाः नाम आधृत्य किञ्चित् कर्म आचर्यते तत्र पाकस्य नाम विशिष्टं स्थानं वर्तते तत्र कलाम् आधृत्य अथवा कलाः आधृत्य मम अयं प्रश्नः यत् स्वपाकिनः जनाः भवन्ति तत्र स्थाल्यां विविधसंस्कृतीनां नाम पाकविशिष्टाः ये विशिष्टपाकवस्तूनि यानि भवन्ति तानि अत्र समायोज्यमानानि सन्ति तानि वस्तूनि तर्हि तत्र अन्तर्जाले अन्तर्जालिके युगे अन्तर्जालीये वा युगे अस्मिन् कोरोनाकालिके तत्र कथमिव प्रचारः जातः कथमिव तत्र विशेषः लाभः गृहीतः सर्वैः अस्तु सर्वप्रथमं सर्वेभ्यो प्रणमामि अहं विषयः बहु साम्प्रतिकं साम्प्रतिकः वर्तते एव यतोहि कोरोनाकालः वर्तते आत्मनिर्भरः भारतः एतदस्माकं प्रधानमन्त्रिणा उक्तम् एवं च अस्माभिः अपि ज्ञातं यत् कोरोनाकाले यतोहि सर्वं पिहितम् आसीत् तर्हि भोजननिर्माणं भवतु वा गृहकार्यं भवतु वा सर्वम् आत्मनिर्भरं भूत्वा स्वयमेव कृतं तर्हि आत्मनिर्भरं तु वयं सर्वेपि कुत्रचित् अभवन् एव पाकस्य यः विषयः आसीत् यत् कथं पाक् माध्यमेन वा पाककला माध्यमेन विभिन्नसंस्कृतीनां तत्र एकत्रीकरणम् अस्ति चेत् अहं मन्ये यत् इदानीं यः कालः वर्तते तस्मिन् काले स्वास्थ्यं सर्वोपरि वर्तते स्वास्थ्यलाभः सर्वोपरि अस्ति
तस्य सेवनम् अस्माभिः कुर्यात् येन अस्माकं स्वास्थ्यस्य लाभः भवेत्। यथा आमलकी अस्ति, तत्र अस्ति वैटमिन् सी अस्ति। केवलम् अहं राजस्थानी अस्मि, राजस्थानस्य केवलं वार्तां करोमि चेत् अत्र वज्रान्नं, यत् बाजरा उच्यते, तस्मिन् फैबर् भवति, लशुनस्य अवलेहः अत्र प्रयोगः क्रियते, तस्मिन् तद् किं भवति हृदयरोगस्य कृते बहु स्वास्थ्यवर्धकं वर्तते, चणकस्य प्रयोगः क्रियते, तस्मिन् प्रोटीन् इत्यादिकं भवति। तर्हि एतेषाम् अधिकाधिकं यदि वयं प्रयोगं कुर्मः चेत् तेन किं भवति, तेन स्वादमपि आगच्छति, एवं च तेन स्वास्थ्यलाभः अपि भवति। बहिर्गत्वा वयम् आनयितुं शक्नुमः, किन्तु इदानीमपि भयः वर्तते यद् यदि बहिस्तात् यदि आनयामः किमपि चेत् कोऽपि कोरोना संक्रमितः तं निर्मितवान् अस्ति चेत् अस्माकं कृते तत्र समस्या भवति, संक्रमितः वयमपि न भवामः, एतादृशी चिन्ता भवति चेत् आत्मनिर्भरं भूत्वा न केवलं स्वस्य कृते अपि तु स्वपरिवारस्य कृते, एवं च इतोपि ये जनाः बहिस्तात् सन्ति, येषां पार्श्वे तावत् उपलब्धं नास्ति भोजनम् इत्यादिकं, तद् निर्माय भोजनं तेषां कृते अपि तत्र उपलब्धं कारयितुं वयं शक्नुमः। अस्तु, तर्हि विभिन्नाः संस्कृतयः अपि भवन्ति, नाम प्रादेशिकी संस्कृतिः तु अस्ति एव, परन्तु यतो हि अन्तर्जाले अस्तु विविधाः संस्कृतयः सम्मिलिताः भवन्ति। कोरोना काले रिक्तः समयः अधिकः आसीत्, तस्य समयस्य उपयोगं कृत्वा अहमपि अन्तर्जालमाध्यमेन पिज्जा इत्यादिकं सर्वेषां कृते, गोलगप्पा इत्यादिकं तु निर्मितं जातम् एव, किन्तु तदेव मया उक्तं यत् अन्यासां संस्कृतीनां भोजनस्य प्रयोगं वयं कर्तुं शक्नुमः, निर्माणं कर्तुं शक्नुमः, किन्तु सर्वोपरि अस्ति स्वास्थ्यं। यथा अस्माकं भोजने किं हरिद्रा इत्यादिकम् अस्ति, तर्हि एवमपि कर्तुं शक्नुमः यत् रेसिपि यद् भवति तत् वैदेशिकी भवितुं शक्नोति वा अन्यक्षेत्रस्य भवितुं शक्नोति, किन्तु यथा हरिद्रा अस्ति वा लशुनम् अस्ति इत्यादिकं सर्वस्य मेलनं कृत्वा किमपि नूतनमपि निर्मातुं वयं शक्नुमः, तर्हि एवमपि भवितुं शक्नुमः। अतः अग्रिमः प्रश्नः वर्तते प्रज्ञातः, प्रज्ञा प्रश्नः वर्तते, तत्र प्रथमः प्रश्नः सर्वस्य कृते तु सर्वस्याः कृते एव प्रथमः एव प्रश्नः वर्तते, एकः एव प्रश्नः अन्तिमश्च असौ। तर्हि प्रश्नः वर्तते, इदानीं कोरोनाकाले साहित्यं प्रति यतोहि एकाकिनः सन्तः किं कुर्मः वयं सर्वे, तर्हि पठनम् आवश्यकं, नाम साहित्याध्ययनम् अतिरिच्य किम् अत्र नाम सुलभं स्यात्, येन ज्ञानमपि वर्धेत, अथ समयस्य अपि तत्र या रिक्तिः अनुभूयमाना अस्ति सा अपि रिक्तिः प्रपूरिता भवेत्। तर्हि लोकसाहित्यं भवति, वैश्विकं साहित्यं भवति, अथवा कीदृशं साहित्यम् एतस्मिन् समये यदा मानसिकरोगः प्रवर्धमानः भवेत्, प्रवर्धमानः स्यात्, नाम प्रवर्धितः अपि रोगः तथाविधः, यतोहि एकाकिनः जनाः नाम अन्तर्मुखिनः जनाः भवन्ति, अन्तर्मुखाः वा भवन्ति, बहिर्मुखाः वा भवन्ति, ये बहिर्मुखाः भवन्ति तेषां कृते इदं बहुपीडादायकं नाम कालखण्डम् अस्ति, खण्डशब्दः नपुंसके अपि अस्ति, एतस्मात् शब्दप्रयोगः कृतः मया। तर्हि ईश्वरनारायणमहोदयः हसति, यतोहि असौ जानाति शब्दस्य सारभूततां। अस्तु, तर्हि प्रज्ञा उत्तरेत् यत् कीदृशं साहित्यं नाम मनुष्यः पठेत्, तथाविधः मनुष्यः पठेत् यः एकाकी सन् इदानीं क्षुब्धः अस्ति, परन्तु समयस्य तेन पठनेन, साहित्यस्य पठनेन जनोऽपि लाभान्वितः भवेत्, अथ समाजोऽपि लाभान्वितः भवेत्, कालस्यापि रिक्तिः या अनुभूयमाना अस्ति सापि उत्तमतया गतः स्यात् समयः। श्रुतः वा प्रश्नः? सम्भवतः तस्याः पार्श्वे अन्तर्जालिकसमस्या वर्तते, सा व्यपगता। आम्, सन्देश कृतवती सा, नेट्वर्क् समस्या अस्ति। अस्तु, तर्हि नाम दृश्याङ्कने सप्रश्नः अपरत्र सार्यते, आम् अत्र योगः स्यात्। प्रश्नः असौ एव प्रश्नः, नाम धीरजमिश्रः आगतः, धीरजमिश्रः समीपे एव वर्तते,
तर्हि असौ उत्तरेत् यत् यत् यः प्रश्नः अस्ति असौ स एव प्रश्नः धीरजमिश्राय। सर्वेभ्यो नमः। पुनरेकवारं प्रश्नकः मया प्रश्नस्तु श्रुत एव तथापि सूक्ष्मेक्षिकया दृष्ट्या मया प्रश्नोऽयम् अतः एकवाक्यपरः प्रश्नः अयं यत् कीदृशं साहित्यं पठनीयं येन एकाकित्वम् अस्मत् समक्षं वर्तते तत् व्यपगतं भवेत्। अवगतम्। सर्वेभ्यो नमो नमः। यः समयः सम्प्रति प्रवर्तितो वर्तते सः समयः वर्तते विशिष्टरोगस्य। अयं कालः यः कालः वर्तते अस्मिन् समये एकः विशिष्टरोगः प्रचलति यस्मिन् विषये केनापि पुरुषेण किञ्चिदपि न अवगतं। कीदृशं स्वरूपम् अस्य, किं लक्षणम्, एतस्मिन् विषये कोऽपि दृढतया वक्तुं न शक्नोति। तथापि अयमेव अस्य रोगस्य, यः रोगः सम्प्रति प्रचलति, किं श्रूयते? एतस्य प्रश्नस्य प्रश्नोत्तरस्य स्थानं भवेत्, प्रज्ञा आगता अस्ति। उचितम् अस्ति। तर्हि अनन्तरं यः प्रश्नः भविष्यति तस्य प्रश्नस्य उत्तरस्य उचितम् सम्यक् सम्यक्। अत एव मया मध्ये विरामः कृतः। अस्तु, प्रज्ञा साम्प्रतं समुपस्थिता वा? आगता किम्? इदानीं तु मध्ये योजिता मया, पुनः गता। अस्ति, एकवारं आगतवती, परन्तु तर्हि ध्वनि न श्रूयते तस्या ध्वनि नायाति, दृश्याङ्कनाय तु दर्शनम् आवश्यकम्। अग्रिम प्रश्ने चलतु। ध्वनिरपि न आगच्छति तस्य। किं मया उच्यते? मया उच्यते विषयस्मिन् न वा, विषयस्मिन् भूमिका नाम भूमिका कथं? एकवारं सम्पर्कं साधयतु तया सह। कर्तनं स्यात्, एडिटिङ्ग् स्यात्, सम्पादनं स्यात्, तस्य उत्तरतः एव। तर्हि चिन्ता नास्ति, अहम् उत्तरिष्यामि प्रश्नस्य। यदि भवताम् आज्ञा भवेत् तर्हि अहं कोऑर्डिनेटर् इति संयोजकः निर्धारितं कुर्यात्। अवश्यमेव धीरज महोदय। तत्तद्देशीया ये जनाः भवन्ति, साहित्यं तु एकं विशिष्टं तत्त्वं भवति, येन तत्त्वेन, येन माध्यमेन वयं स्वस्वचित्तनिष्ठाया भावना वर्तते तस्याः भावनायाः प्रकाशनम् अस्माभिः क्रियते। साहित्यम् एकं नितान्तं विशिष्टं तत्त्वम् अस्ति। एतत्तु साहित्यं प्रादेशिकं भवति, कश्चन राष्ट्रियं भवति, कश्चन भवता एकं वाक्यम् उक्तं वैश्विकं साहित्यम्, एतदपि एकं साहित्यस्य विशिष्टाविधा वर्तते। तर्हि अस्माकं या रुचिः भवति, सर्वप्रथमं कीदृशं साहित्यस्य अध्ययनम् अस्माभिः करणीयं, कस्मिन् साहित्ये अस्माकं चित्तलयः भवति, एतेषां प्रश्नानां सामान्यतया एकमेव उत्तरम् अस्ति यत् यस्मिन् साहित्ये, यस्मिन् विषये अस्माकं रुचिः स्यात्, अस्माकं चित्तस्य लयः स्यात्, तदनुसारमेव अस्माभिः कस्मिंश्चपि साहित्ये यतनीयं। यतोहि
चिन्तयन्तु वयं सर्वे संस्कृतज्ञाः यादृशी रुचिः अस्माकं चित्ते अस्माकं मनसि हृदये वा अभिज्ञानशाकुन्तल पठनकाले यादृशी रुचिः स्यात् यादृशी रुचिः यादृशी आनन्दः यादृशः आनन्दः भविष्यति अभिज्ञानशाकुन्तल पठनकाले तादृशः आनन्दस्य प्रादुर्भावः कदापि आङ्ग्लसाहित्य पठनकाले उत जर्मन साहित्यस्य यदि वयं यदि केनापि पुरुषेण वैश्विक विभिन्न साहित्यस्य रचनायाः यदि अनुवादः अपि अनुवादमपि यदि कश्चित् पठति तथापि यादृशः आनन्दस्य प्रादुर्भावः यादृशस्य आनन्दस्य अनुभवः रुच्यानुरूपं साहित्यपठने भविष्यति तादृशस्य आनन्दस्य अनुभवः कदापि अनुवाद इदानीम् आनन्दे ग्रहणकालः वर्तते तर्हि आनन्दग्रहणकाले कीदृशं साहित्यं नाम अधीतव्यं सर्वैः अध्येतव्यं नाम येन एकाकित्वं नाम यथा एकाकी सन् कश्चित् यतो हि बहिर्मुखाः ये भवन्ति मया पूर्वम् उक्तं तादृशं किं साहित्यं पुस्तकानि यानि कानि भवितुम् अयमपि एकः प्रश्नः एतत् कृते सर्वप्रथमम् अस्माभिः ज्ञातव्यम् अस्ति यत् तस्य पुरुषस्य सम्प्रति या दशा वर्तते एकाकी दशा तस्याः दशायाः मूलभूतं कारणं किम् सर्वप्रथमम् अस्य विषयस्य विषये किञ्चित् अस्माभिः ज्ञातव्यं यदा अस्माभिः तत् कारणं अस्माभिः तत् कारणस्य उद्घाटनम् अभवत् तदनन्तरं यत् कारणमस्ति एकाकी अवस्था वर्तते कस्यापि पुरुषस्य तस्य पुरुषस्य या अवस्था सम्प्रति या अवस्था वर्तते तस्याः अवस्थायाः मूलभूतं कारणं किम् एतस्मिन् विषये किञ्चित् विचार्य अनन्तरं तत्कृते अस्माभिः किञ्चित् वक्तव्यं शृणोतु अतः परं भवद्भिर् अयं साहित्यं पठनीयम् अयम् इदं साहित्यं तत्कृते भवतां कृते अनुकूलम् अस्ति भवतां कृते किञ्चित् लाभकरं भविष्यति अनैव रीत्या अस्माभिः किञ्चित् तेन पुरुषेण वक्तव्यम् अस्ति यतोहि आनन्दप्राप्तये रुचेः पर रुचि एव एकं विशिष्टं तत्त्वम् अस्ति यः यत् तत्त्वं कस्यापि पुरुषस्य कस्मिन्नपि विषये योजनाय मूलभूतं कारणं भविष्यति यदि रुचिरस्ति तर्हि तस्य हृदये आनन्दोत्पत्ति भविष्यति रुचेः कृते किं कारणम् अस्ति येन कारणेन अस्य पुरुषस्य इयम् अवस्था जाता इति विज्ञाय अनन्तरं तेन सह अस्माभिः किञ्चित् वक्तव्यम् अस्तु प्रश्नस्य आशयः वस्तुतः आसीत् यतोहि सर्वदैव एकाकित्वं यथा दूरं भवेत् तदर्थम् आध्यात्मिकचिन्तनम् आध्यात्मिकग्रन्थपठनम् एवं कारणं उच्यते वस्तुतः परन्तु इतोपि साहित्यं वर्तते यथा यत्र एकाकित्वस्याः नाम एकाकी भावनायाः यः नाम भावविशेषः वर्तते सः अपगतः स्यात् नाम विशिष्टं किमपि लेखितुं शक्नोति कश्चित् तथा विधा रचना भवितुम् अर्हति न केवलं वीराणामेव तावत् व्यक्तिवृत्तं पठितुं शक्नुमः वयम् एवमेव किञ्चित् अस्ति अस्तु बहु सम्यक् विविधा रचना भवन्ति नवीनमपि सर्जनं भवेत् इति अद्यापि प्रचलति अद्यापि नवीनं सर्जनं प्रचलति अस्मिन्नेव काले एका कविकुलगुरु कालिदास विश्वविद्यालयेन एका कोरोना विषये कविसङ्गोष्ठी सञ्जाता तस्यां सङ्गोष्ठ्यां मयापि कानिचन पद्यानि तत्र सम्प्रत्य अधुनापि रचना नवीनसाहित्यस्य रचना नवीनानि सर्वमपि अद्यापि प्रचलति परन्तु अस्माकं तत् प्राप्तये यत् मूल कारणम् अस्ति अयं माध्यमः वर्तते अन्तर्जालीयः अयं माध्यमः वर्तते तत् सर्वं प्राप्ते सम्यक् तर्हि अग्रिमः प्रश्नः स्यात् परन्तु एकः प्रश्नः अस्ति कस्य डाक्टर् मिश्रं प्रति
कम माम अस्तु भारद्वाज महोदयस्तु मत मत मित्रमलयः वर्तते मम प्रश्नः अस्ति कोरोना काले सर्वे जनाः स्वस्व गवाक्षेषु आगत्य घंटिका वादनम् अकरोत् वाद्य यंत्राणि अवादयत् अवादयन् तदा तस्य कः अभिप्रायः मिश्र महोदयः संक्षेपेण वदतु कस्य अभिप्रायः गवाक्षेषु आगत्य नारायण मिश्रं प्रति कः प्रश्नः पुनः गवाक्षम् आगत्य गवाः अस्तु अस्तु कोरोना काले जनाः भारतीयाः स्वस्व गवाक्षेषु आगत्य घंटिका वादनम् अकरोत् अस्तु आते यंत्राणि अवदन् सर्वैः अभिप्रायः ज्ञातः नाम तत्र जनजागरणं वस्तुतः अथ समये तादृशे समये जनाः अत पूर्वमेव मया उक्तं यत् एकाकिनः सन्तः किं कुर्वन्ति जनाः नाम आत्मचिन्तने तथा विमुग्धाः भवन्ति यत् नाम रोगिणः इव प्रतिभान्ति तर्हि रोगिणः न भवन्तु तत्रापि उत्साहः वर्तते उत्साहभाववर्धनं भवेत् वयं किमपि कुर्मः तत्र रोगं प्रति जागरणं भवेत् अथवा वयं सर्वे समेत्य रोगविशेषम् अपाकर्तुं शक्नुमः तथा विधा समस्या नाम उत्थिता अस्ति आचार्य विषयस्मिन् नामपि किन्तु किञ्चित् वक्तुम् इच्छामि विशिष्टम् अस्ति यः प्रश्नः भारद्वाजेन कृतो वर्तते उपस्थापितो वर्तते अत्र एकं पौराणिकी मान्यता वर्तते अस्माकं भारतीयानां यत् घण्टावादनेन शङ्खवादनेन मृताः भवन्ति इति मया यत् चिन्तितं मया यत् विषयेऽस्मिन् किञ्चित् चिन्तितम् अस्ति तत्तु इदमेव अस्ति यत् या पौराणिकी मान्यता वर्तते तामेव मान्यताम् अनुसृत्य प्रधानमन्त्रिणा अस्माभिः अस्य कर्मकृते अस्माकं प्रचोदिता वक्तुम् अर्हति परन्तु असौ महोदयः इदानीं किञ्चित् ब्रूयात् ततः पूर्वं स्व अन्म्यूट् इति करोतु ध्वन्यङ्कने नायाति तर्हि इतः पूर्वम् एकवाक्यमेव वदामि वस्तुतः तदपि चिन्तनं स्यात् नाम स्यात् स्यात् अपि वा आसीत् परन्तु यथा विज्ञानिनः ये भवन्ति तेषां पक्षः यः वर्तते तत् पक्षम् आश्रित्य मनोविज्ञानिनः ये सन्ति तं पक्षम् आश्रित्य तेषां पक्षः पक्षम् आश्रित्य मया अयं विषयः उत्थापितः अहं वदामि अस्तु इदानीं कृष्णनारायण प्रश्नस्य उत्तरं किं स्याद् इति तत्र नाम यः शत्रुः भवति तस्य कृते यदि अस्माभिः सम्भूय ध्वनिः क्रियते तदा तस्य प्रतिकारः भवति तस्य यः आत्मविश्वासः भवति शत्रोः न्यूनः भवति कारणम् एतस्य उदाहरणं ददामि गीतायाः उदाहरणेन यदा कथ्यते पाञ्चजन्यं हृषीकेशः है न धनञ्जयः इत्यादयः ये शङ्खाः आसन् तान् शङ्खान् पाण्डवाः अवादयन् तत्तत् शङ्खाद्वारा कृतेन नादेन धार्तिराष्ट्राणां हृदयानि व्यधारयन्त अर्थात् तेषां यः उत्साहः आसीत् तस्मिन् उत्साहे न्यूनता समाप्ता एतदभिलक्ष्यैव कोरोना नामकः यः महाशत्रुः भारतीयराष्ट्रस्थानी भूतः या कोरोना इत्याकारिकाया महामारी तस्याः महामार्याः प्रतिकाराय अस्माभिः सम्भूय ध्वनिनादः तत्र विविधैः पात्रैः अस्माभिः ध्वनेः नादः कृतः तेन नादेन कोरोनाख्यस्य महामार्याः प्रतिकारः अथ च ये कोरोना योद्धारः आसन् यावन्तः तेषां हृत्सु उत्साहवर्धनम् एतत् अस्माभिः असौ एव विषयः पुनः अस्तु सम्यक् सम्यक् अयमेव विषयः पूर्वम् आसीत् उक्तं शोभनं इदानीं प्रज्ञामुद्दिश्य प्रज्ञा एवं प्रश्नम् उत्तरिष्यति वा यत् भूराजनीतिकी व्यवस्था या इदानीम् अस्ति तस्यां व्यवस्थायाम् अस्याः वसुधैव कुटुम्बकम् इत्यस्याः भावनायाः प्रासङ्गिकता कथं कारं स्यात् इति उत्तरति वा
संक्षेपेण वदतु नाम वर्तमान सन्दर्भे भूराजनीतिकी व्यवस्था या वर्तते वर्ल्ड जियोपॉलिटिकल सिस्टम इति आंग्ले वदामः तर्हि नाम राजनैतिके परिदृश्ये यत्किमपि वयं पश्यामः अस्तु भू शब्दम् अपहाय तर्हि राजनैतिके परिपटले यत्किमपि वयं पश्यामः भारतं किमपि करोति चीन राष्ट्रं किमपि करोति संयुक्त राज्य अमेरिका देशः किमपि अन्यत् विधानं करोति सूच्यौषध प्रयोगं विदधाति अपरः देशः किमपि अन्यत् कर्म करोति अन्यः किमपि आक्षिपति एतस्मिन् प्रसङ्गे नाम एतादृशे प्रसङ्गे वसुधैव कुटुम्बकं सा भावना कथञ्चित् प्रतिहता भवति वा अप्रतिहता वा भवति प्रासंगिकता एतस्याः भावनायाः कथं कार्यं पश्यति यतोहि आक्षेपः जायमानः अस्ति चीनेन सर्वत्र प्रसारितः अयं रोगविशेषः तर्हि वसुधैव कुटुम्बकं कथं स्यात् एकत्र वसुधायाः कश्चन खंड विशेषः परस्पर विरुद्धता का विरुद्धता चीनेन रोगयं प्रसारितः वसुधैव कुटुम्बकं तर्हि कथं भविष्यति वसुधैव कुटुम्बकं इति एतस्मै अत एव प्रश्नः कृतः मया यत् सर्वैः इदानीम् अयम् अस्माभिः प्रश्नः नाम शीर्षकः उद्भावितः वा शीर्षकं वा उद्भावितं यत् वसुधैव कुटुम्बकम् इत्यस्य कोरोना काले भावनायाः कोरोना काले अध्यन्तर्जालं अन्वर्थता अस्ति परन्तु कश्चन देशविशेषः एव पृथक् कृतः कारितश्च सर्वैः यत् अयं देशविशेषः नाम पृथग् एव भावनीयः एतादृशे प्रसङ्गे प्रासङ्गिकता अस्ति वसुधैव कुटुम्बकम् इत्यस्य प्रज्ञा स्वप्रज्ञां व्यवहृत्य तरेत् वस्तुतः समयः जातः तस्य कृते वसुधायुर्वेद इत्यस्य आवश्यकता वर्तते तर्हि संयोजकः एव वदेत् तस्य कृते वसुधायुर्वेद इत्यस्य आवश्यकता वर्तते मया उक्तं यत् यतोहि भू राजनैतिक व्यवस्था तु पृथक् एव अस्ति यतोहि चीन देशीयः यः विषाणुः अस्ति तस्य प्रसरणं तथा भवेत् इति सर्वे जानन्ति तस्य कृते कार्यं प्रचलति कथं प्रचलेत् अप्रचलत् अस्य विषाणुः संक्रमणं तस्य कृते अहं तु यत् इदानीं तु समयः जातः अतो हि एकनिमेषेन उत्तरितुं शक्नुयात् असौ प्रज्ञा आं वदतु प्रासङ्गिकता उद्भावनीया अस्ति वसुधैव कुटुम्बकम् इत्यस्य विरोधाभासिके काले दृश्यम् करोतु पुनः केवलं वदतु तदानीं स्यात् वा महोदयः समयः पर्याप्तः जातः रत्नेश चतुर्वेदी असोपि न आगतः कोऽपि बहु शोभन इयं चर्चा अस्तु तर्हि समेषां कृते धन्यवादः संहरामि न आम् अस्तु तर्हि येपि नाम अत्र उपस्थिताः येपि उत्तरं प्रदत्तवन्तः तेभ्यः समेभ्यः मम नाम हार्दाः शुभाशयाः सर्वे प्रति मञ्चसञ्चालनम् इदानीं समापयामि नमो नमः